अथ श्रीचिरञ्जीविरामायणम्। पायात् क्षीराप्तिशायी कमलभवनुतः कोसलेन्द्रस्य पुत्रः रामः सौमित्रियुक्तः कुशिकसुतगिरा ताटका प्राणहारी। यज्ञम् निर्वर्त्य गङ्गा सुचरितमुदितः पावयन्स्तामहल्याम् सीतामुत्पाय जित्वा पतिभृगुतनयम् प्राप्य हर्षादयोध्याम्। श्रीरामम् नौमि कैकेय्यभिलषितवरात् खिन्नमालोक्य तातम् तद्वाचा त्यक्तराज्यम् झटिति वनगतम् मैथिली लक्ष्मणाभ्याम्। स्वर्गस्थेराग्निशोकात् कृतनुति भरत प्रार्थनात् पादुके स्वे दत्त्वास्मै तन्निवृत्त्या स्थितमनुजयुतम् सेवितम् चित्रकूटे। हत्वारण्ये विराधम् मुनिनिकरमुदे पञ्चवट्यामुषित्वा वैरूप्यात् शूर्पणख्या कुपितखरमुखान् ध्वंसयित्वार्धयामम्। मारीचम् मर्दयित्वा दशवदनरुताम् तत्र सीतामदृष्ट्वा दग्ध्वा क्रुद्धम् कबन्धम् शबरिवनितया पूजितम् राममीडे। पम्पातीरे हनूमत् पटुतरवचनात् दृश्यमूकम् च गत्वा कृत्वा सुग्रीवसख्यम् निशितशरवरै सप्तसालांश्च भित्त्वा हत्वा सुत्रामपुत्रम् दिनकरजनुषस्तस्य राज्यम् च दत्त्वा सेनानीतैः कपीशैर्विजितसकलभू मण्डलम् राममीडे। सेतुम् बद्ध्वा समुद्रे सकलबलयुतम् रावणम् कुम्भकर्णम् हत्वा तत्पुत्रवर्गम् तदनुजमभिषिच्याथ लङ्काधिनाथम्। सीताम् लब्ध्वाग्निशुद्धाम् सकलसुरनुतम् पुष्पयानाधिरूढम् सुग्रीवाद्यैरुपेतम् रघुपतिमनिशम् प्राप्तराज्यम् नमामि। सकृदपि यदि रामेत्युच्चरन्यस्तु मर्त्यः सकलदुरितसङ्गैः संयुतो वापि नूनम् न निवसति समातुर्गर्भवासी कदाचित् निवसति हरिलोके नास्ति सन्देहलेशः। निवसति हरिलोके नास्ति सन्देहलेशः।